नमो नमः। अद्य गुरुपूर्णिमावसरे सर्वेभ्यः वैदिकगणसदस्येभ्यः मदीयाः प्रणामाः शुभकामनाश्च निवेद्यन्ते। अद्य अस्मिन् अवसरे किमपि वक्तव्यम् इति श्रीमता देशराजशर्मणा आदिष्टोऽहं किमपि अल्पं स्वल्पं भाषणं करिष्ये। आदौ सर्वेभ्यः गुरुभ्यो मे प्रणामः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अत्र तस्मै श्री गुरवे नमः इत्यत्र एकवचनं प्रयुक्तं श्री गुरवे इति, किन्तु अस्माकं सर्वेषां बहवो गुरवः भवन्ति। तेभ्यः सर्वेभ्यः अस्माभिः आनुण्यं प्रदर्शनीयं। तेभ्यः सर्वेभ्यः प्रणामाः कर्तव्याः अस्मिन् दिने। अस्मिन् अवसरे अहं स्मरामि मम गुरून्। आदौ संस्कृताध्यापकाः मे यदा अहं 10 वर्षीयः आसम् तदानीं मे गुरवः श्रीमन्तः वामनशास्त्रिणः भागवतमहोदयाः आसन्। तैरहम् अ आ इ इत्यारभ्य रामः रामौ इति आरभ्य शब्देन्दुशेखरं यावत् 12 वर्षाणि व्याकरणं पाठितः। तेभ्यः सर्वेषु मे गुरुषु अधिकं प्रणामाः निवेद्यन्ते। तदनन्तरं श्रीमन्तः पंडित नरहरशास्त्रिणः भिडे महोदयाः मे गुरवः आसन्। यदा अहं शालान्तपरीक्षार्थं संस्कृताध्ययनं कुर्वाणः आसम् तदानीम् एतेषां सकाशे मया यादृशम् अध्ययनं कृतं तत् किञ्चित् निवेदयामि। शनिवासरे रविवासरे च प्रतिसप्ताहं तेषां गृहं गन्तव्यमासीत्। तदानीं नियमद्वयमासीत्। यदि एकस्यापि प्रश्नस्य उत्तरम् अयथार्थं प्रदत्तं तर्हि गृहं गन्तव्यं, पुनः न कदापि आगन्तव्यम् इति प्रथमः नियमः। अन्यः नियमः आसीत् 5 मिनिटात्मकं यदि तत्र कालव्ययः स्यात् तर्हि गृहं गन्तव्यं, पुनः न कदापि आगन्तव्यम् इति नियमद्वयं तत्र आसीत्। मया एतयोर्नियमयोर्पालनं कृत्वा 1 संवत्सरं यावत् संस्कृताध्ययनं कृतम्। तेषां मार्गदर्शनेन मया संस्कृतशिष्यवृत्तिः, जगन्नाथशङ्करशेठ शिष्यवृत्तिः इति शिष्यवृत्तिः या महाराष्ट्रे प्रसिद्धा आसीत् सा मया सम्प्राप्ता। तदनन्तरं पुण्यपत्तन विश्वविद्यालये श्रीमन्तः SD जोशी महोदयाः मे व्याकरणाध्यापकः आसन्, प्रधानाध्यापकः आसन्। तैः अहं महाभाष्यं परिभाषेन्दुशेखरः इति ग्रन्थद्वयं पाठितम्। तदानीं प्रतिदिनं तेषां गृहं गन्तव्यम् आसीत्। आमूलचूलं केषाञ्चित् एतेषां ग्रन्थानां खण्डानां, न सर्वेषां, न सम्पूर्णतया, किन्तु केषाञ्चित् खण्डानाम् अध्ययनं मया तेषां सविधे कृतं। तदनन्तरम् अहं मम PhD पदवी प्राप्त्यर्थं फिलाडेल्फिया नगरं सम्प्राप्तः। तत्र मे भूयांसः गुरवः आसन्। तेषु प्रधानाध्यापकाः भाषाशास्त्रे ह्यूनिग्स्वाल्ड् महोदयाः मे प्राचार्याः आसन्। मे प्रधानाध्यापकाः तत्र
डाक्टर् कार्दोना महोदयाः आसन्। तदनन्तरं कार्दोना महोदयानां ये गुरवः प्राचार्य थीमे महोदयाः, ते अपि जर्मनी देशतः तत्र कञ्चित् कालम् आगताः आसन्। तेषां सविधेऽपि मया कञ्चित् कालम् अध्ययनं कृतम्। अन्यश्च मे गुरुः तत्र आसीत्, प्राचार्यः बिमल कृष्ण मतिलाल इति प्रख्यातः नैयायिकः, सोऽपि मे तत्र गुरुः आसीत्। तदनन्तरमहं मिशिगन् विद्यापीठे प्राध्यापकत्वं स्वीकृतवान्। तदनन्तरं मे शिष्याः अपि मे गुरवः अभूवन्, यतः तेषां प्रश्नानां चिन्तनं कुर्वता मया मम बहुतरं संशोधनं सम्पादितम्। अस्मात् कारणात् मे शिष्याः अपि मे गुरवः सञ्जाताः इत्यहं प्रतिजानामि। तत्र उपनिषत्सु गुरुशिष्यसंवादः ईदृशो वर्तते, येन शिष्येण अध्ययनं सम्पूर्णं कृतम्, अधुना च सः गृहं गन्तुम् उद्यतः। तस्मै अयम् उपदेशः क्रियते, सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः, सत्यात् न प्रमदितव्यम्। इत उत्तरं गुरुः ब्रूते तदस्माभिः मनसि निधेयम्। गुरुः ब्रूते, यानि अस्माकं सुचरितानि तानि त्वया उपास्यानि। अस्माकं सुचरितान्येव त्वया उपास्यानि, अन्यानि त्वया न उपास्यानि, नो इतराणि इति सः गुरुः ब्रूते। तदनन्तरं स ब्रूते, अस्मच्छ्रेयांसः अपि ब्राह्मणाः सन्ति, तेषामपि आदरः भवता कर्तव्यः। ये के च अस्मच्छ्रेयांसो ब्राह्मणाः, तेषां त्वया आसनेन प्रश्वसितव्यम्। एवं तेषाम् अन्येषामपि त्वया आदरः कर्तव्यः इति स गुरुः शिष्यान् प्रति ब्रूते। एकं केवलं श्लोकं पठित्वा मम अल्पीयः भाषणम् अहं समाप्तिं नयामि। तोयैरल्पैरपि करुणया भीमभानौ निदाघे, मालाकारं व्यरचि भवता यातरोरस्य पुष्टिः, सा किं शक्या जनयितुमिह प्रावृषेण्येण वारां, धारासारान् अपि विकिरता विश्वतो वारिदेन। एतत् किञ्चिदुक्त्वा अहं मम अल्पीयः भाषणं समाप्तिं नयामि। पुनरेकवारं सर्वेभ्यः प्रणामाः, शुभकामनाश्च।